भद्र काली भद्रकाली का कपालिनी गुह्यकाली महाकाली गुरुकुल्ला विरोधिनी कालिका कालरात्रिश्च रात्रिश्च महाकालनितम्बिनी कालभैरव भार्या च कुलवत्म प्रकाशिनि कामदा कामिनी काम्या स्वभाविनी कस्तूरी रसनीलाङ्गी कुञ्जलेश्वर गामिनी ककारवर्ण का वर्ण सर्वाङ्गी कामिनी कामसुन्दरी कामार्ता कामरूपा च कामधेनु कलावती कान्ता कामस्वरूपा च कामाख्या कुलपालिनी कुलीना कुलवत्यम्बा दुर्गा दुर्गतिनाशिनी कौमारी कुलजा कृष्णा कृष्णदेहा कृशोदरी कृशाङ्गी कुलिशाङ्गी च कृङ्कारी कमला कला करालास्या कराली च कुलकान्ता पराजिता उग्रा चोग्र प्रभा दीप्ता विप्रचित्ता महाबला नीला बलाका च मात्रा मुद्रा पितासिता सिता ब्राह्मी नारायणी भद्रा सुभद्रा भक्तवत्सला माहेश्वरी च चामुण्डा वाराही नारसिंहिका वज्राङ्गी वज्र कङ्काली शिवा मालिनी नरमुण्डाली गलद्रक्त विभूषणा रक्तचन्दन सिक्ताङ्गी सिन्दूरारुणमस्तका घोररूपा घोरदं श्रा घोरा महादंशा महामाया सुदती युग सुलोचना विरूपाक्षी विशालाक्षि त्रिलोचना शारदेन्दु प्रसन्ना स्या स्फुरत् स्मेराम्बुजेक्षणा अट्टहास प्रसन्ना स्या स्मेर वक्त्रा सुभाषिणी प्रसन्न पद्मवदना स्मितास्याप्रियभाषिणी कोट कुलश्रेष्ठा महती बहुभाषिणी सुमतिः कुमतिश्चण्डा चण्डमुण्डातिवेगिनी प्रचण्डा चण्डिका चण्डी चार्चिका चण्डवेगिनी सुकेशी मुक्तकेशी च दीर्घकेशी केशी, केशी महत्कचा प्रेत कर्णपूरा प्रेतपाणि सुमेखला प्रेतासना प्रिय प्रेता, प्रेता प्रेत कृतालया श्मशानवासिनी पुण्या पुण्यदा कुलपण्डिता पण्डिता पुण्यालया पुण्यदेहा पुण्यश्लोकी च पावनी पुत्रा पवित्रा परमा पुरा पुण्यविभूषणा पुण्यनामी भीतिहरा वरदा खड्गपाणिनी निमुण्डहस्तशस्ता च छिन्नमस्ता सुनासिका दक्षिणा श्यामला श्यामा शान्ता पीनोन्नतस्तनी दिगम्बरा घोररावा सिक्न्ता रक्त घोररावा शिवा खड्का विशङ्का मदनातुरा मत्ता प्रमत्ता प्रमदा सुधा सिन्धु निवासिनी अतिमत्ता महामत्ता सर्वाकर्षणकारिणी गीतप्रिया वाद्यरता प्रेत नृत्यपरायणा चतुर्भुजा दशभुजा अष्टादशभुजा तथा कात्यायनी जगन्माता जगती परमेश्वरी जगद्बन्धुर्जगद्धात्री जगदानन्दकारिणी जन्ममयी हैमवती महामाया महामहा नागयज्ञोपवीताङ्गी नागिनी नागशायिनी नागकन्या देवकन्या कन्या गन्धर्वी किन्नरेश्वरी मोहरात्रि महारात्रि दारुणा भासुराम्बरा विद्याधरी वसुमती यक्षिणी योगिनी जरा राक्षसी डाकिनी वेदमयी वेद विभूषणा श्रुति स्मृतिर्महाविद्या गुह्य विद्या पुरातनी चिन्त्या चिन्त्या स्वधा स्वाहा निद्रा तन्द्रा च पार्वती अपर्णा निश्चला लालोला सर्वविद्या तपस्विनी गंगा काशी शची सीता सती सत्यपरायणा नीतिः सुनीतिः सुरुचिस्तुष्टि पुष्टिर्धृति क्षमा वाणी बुद्धिर् महालक्ष्मी नील सरस्वती श्रोतस्वती सरस्वती मातङ्गी विजया जया नदी सिन्धुः सर्वमयी तारा शून्यनिवासिनी शुद्धा मेधा मेधालाकिनी बहुरूपिणी स्थूला सूक्ष्मा सूक्ष्मतरा भगवत्यनुरूपिणि परमाणुस्वरूपा चिदानन्द स्वरूपिणि सदानन्दमयी सत्या सर्वानन्द सुनन्दानन्दिनी स्तुत्या स्तवनीय स्वभाविनी रङ्गिणी टङ्किणि चित्रा विचित्रा चित्ररूपिणी पद्मा पद्मालया पद्ममुखी पद्मविभूषणा राकिणी शाकिनी क्षान्ता राकिणी रुधिरप्रिया भ्रान्तिर्भवानी रुद्राणि मृडानि शत्रुमर्दिनी उपेन्द्राणि महेन्द्राणि ज्योत्सा चन्द्र सूर्यात्मिका रुद्रपत्नी रौद्री स्त्री प्रकृति पुमान् शक्तिर्मुक्तिर्मतिर्माता भक्तिर्मुक्ति पति सर्वेश्वरी सर्वमाता सर्वाणि हरवल्लभा सर्वज्ञा सिद्धिदा सिद्धा भव्या भव्या भयापहा कर्त्री हर्त्री पालयित्री शर्वरी तामसी दया तमिस्रा तामसी स्थानु, स्थिरा धीरा तपस्विनी चार्वङ्गी चञ्चलालो लज्जिह्वाचारु चरित्रिणी त्रपात्रपावती लज्जाभिलज्जा हर यौवती सत्यवती धर्मनिष्ठा श्रेष्ठा निष्ठुरवादिनी गरिष्ठा दुष्ट संहर्त्री विशिष्टाश्रेयसीघृणा भीमा भयानका भी प्रभावती वागीश्वरी श्री यज्ञकर्त्री यजुप्रिया रिक्सा माथर्व निलया रागिणी शोभना सुरा कलकण्ठी कम्बुकण्ठी वेणुवीणा परायणा वंशिनी वैष्णवी स्वच्छा धात्री त्रिजगदीश्वरी मधुमती कुण्डलिनी शुद्धि सुचिस्मिता। शुचि स्मिता रामा रोहिणी रेवती मखा शङ्खिनी चक्रिणी कृष्णा गदिनी पद्मिनी तथा शूलिनी परिघास्त्रा च पाशिणि शार्ङ्गपाणिनि पिनाकधारिणी वनमालिनी रथिनी समरप्रीता वेगिनी रणपण्डिता जटिनी वज्रिणी नीलालावण्याम्बुधचन्द्रिका बलिप्रिया सदा पूज्या दैत्येन्द्रमथिनी तथा महिषासुरसंहर्त्री कामिनी रक्तदन्तिका रक्तपारुधि राक्ताङ्गी रक्तखर्परधारिणी रक्तप्रिया मां सरुचिर्वास वासक्त गलच्छोडितमुण्डाली कण्ठमाला विभूषणा शवासनाचितान्तस्था महेशी वृषवाहिनी व्याघ्रत्वगम्बराचीन चैलिनी सिंहवाहिनी वामदेवी महादेवी गौरी सर्वज्ञभामिनी बालिका तरुणी वृद्धा वृद्धमाता जरातुरा सुभ्रूर्विलासिनी ब्रह्मवादिनी ब्राह्मणी सती सुप्तवती चित्रलेखा लोपामुद्रा सुरेश्वरी अमोघारुन्धती तीक्ष्णा भोगवत्यनुरागिणी मन्दकिनी मन्दहासा ज्वाला मुख्य सुरान्तका मानदा मानि मान्या माननी मदातुरा मदिरामे दुरोन्मादा मे साध्या प्रसादिनी सुमध्यानन्द गुणिनि सर्वलोकोत्तमोत्तमा जयदा चित्वरी जयित्री जय, जय, जय श्री जय सुखदा शुभदा सत्या सभा संक्षोभकारिणि शिवदूती भूतिमती विभूतिर्भूषणानना कौमारी कुलजा कुन्ती कुलस्त्री कुलपालिका कीर्ति यशस्विनी भूषा भूष्टा भूतपतिप्रिया सुगुणा निर्गुणा दिष्टा निष्ठा काष्ठा प्रकाशिनी धनिष्ठा धनदा धा धान्या वसुधा सुप्रकाशिनी पूर्वी गुर्वी गुरु षड् गुणा त्रिगुणात्मिका राज्ञा माज्ञा महाप्राज्ञा सुगुणा निर्गुणात्मिका महाकुलीना निष्कामा सकामा काम कामदेव कला रामाभिरामा शिवनर्तकी नर्तकी कल्पलता जागृति दीनवत्सला कार्तिकी कृत्तिकाकृत्या अयोध्या विषमा समा सुमन्त्रा मन्त्रिणी घूर्णाह्रादिनी क्लेशनाशिनी त्रैलोक्यजननी हृष्टा निर्मां सामलरूपिणी तडागनिम् जठरा शुष्क मांसास्थिमालिनी अवन्ति मधुरा त्रैलोक्या पावन क्षमा व्यक्ता व्यक्तानेकमूर्ति भीमनादिनी क्षेमङ्करी शाङ्करी च सर्वसम्मोहकारिणि ऊर्ध्व तेजस्विनी कृ महातेजस्विनी तथा अद्वैता योगिनी पूज्या सुरभिः सर्वमङ्गला सर्वप्रियङ्करी भोग्या धननी पिशिताशणा भयङ्करी पापहरा निष्कलङ्का वशङ्करी आशा तृष्णा चन्द्रकला निद्राणा वायुवेगिनी सहस्र सूर्य सङ्काशा चन्द्रकोटि समप्रभा निशुम्भ शुम्भ संहर्त्री रक्तबीज विनाशिनी मधुकैटभ संहर्त्री महिषासुरघातिनि वह्निमण्डलमध्यस्था सर्वसत्त्व प्रतिष्ठिता सर्वाचारवती सर्व देव कन्याधिदेवता दक्ष कन्या दक्ष यज्ञनाशिनी दुर्गतारिणी यिज्या पूज्या विभाभूतिः सत्कीर्तिर्ब्रह्मचारिणी रम्भोरुश्चतुरारा का जयन्ती वरुणाकुहुः मनस्विनी देवमाता यशस्या ब्रह्मवादिनी सिद्धिदा वृद्धिदा वृद्धि सर्वाद्या सर्वदायिनी आधाररूपिणी ध्येया मूलाधार निवासिनि आज्ञा प्रज्ञा पूर्णमना चन्द्रमुख्यनुकूलिनी भावदूकानिम्ननाभिः सत्यसन्धा दृढव्रता आन्वीक्षिकी दण्डनी तिस्त्रयी ज्वालिनी ज्वलिनी शैलतनया विन्ध्यवासिनी प्रत्यया खेचरी धैर्यातुरी विमलातुरा, विमला तुरा प्रगल्भावारुणि क्षामा दर्शिनी विस्फुलिङ्गिनी भक्तिः सिद्धिः सदा प्राप्तिः प्रकाम्या ईक्षा मा। ईक्षासिद्धिर्वशित्वा च ईषित्वोर्ध्वनिवासिनी लघिमा चैव सावित्री गायत्री भुवनेश्वरी मनोहरा चिता दिव्या देव्युदारा मनोरमा पिङ्गला कपिला रसिका रसा सुषुम् योगवती गान्धारी नवकान्तका पाञ्चाली रुक्मिणी राधा राध्या वामाचराधिका अमृता तुलसी वृन्दा कैटभी कपटेश्वरी उग्रचंडेश्वरी, वीरजननी वीर जननी वीर, यशोदाख्या देवकी देवमानिता निरञ्जना चित्रदेवी क्रोधिनी कुलदीपिका कुल रागीश्वरी ज्वाला मातृका द्राविणी द्रवा योगीश्वरी महामारी भ्रामरी बिन्दुरूपिणी दूती प्राणेश्वरी गुप्ता बहुला डामरी प्रभा कुब्जिका ज्ञानिनी ज्येष्ठा भुषुण्डी प्रकटाकृतिः द्राविणी गोपिनी माया काम प्रिया शाकम्भरी गोकनदा सुसत्या च तिलोत्तमा अमेया विक्रमा क्रूरा सम्यक् चीला त्रिविक्रमा स्वस्तिर्हव्यवहा प्रीतिरुक्मा धूम्रा चिरङ्गदा तपिनी तापिनी विश्वभोगदाधारिणी धरा त्रिखण्डारोधिनी वश्या सकला शब्दरूपिणी बीजरूपा महामुद्रा वशिनी योगरूपिणी कुसुमानङ्ग मेखलानङ्गरूपिणि अनङ्ग अनङ्गमालिनी कामेश्वरी सर्वार्थसाधिका सर्वतन्त्रमयी सर्वमोदिन्यानन्दरूपिणी वज्रेश्वरी च जयिनी सर्व षडङ्गयुवती योगे युक्ता ज्वालांशु दुराशया दुराधारा दुर्जया दुर्गरूपिणी दुरन्ता दुष्कृतिहरा हरा दुर्ध्ये या दुरतिक्रमा हंसेश्वरी त्रिलोकस्था शाकम्भर्यनुरागिणी त्रिकोण निलया नित्या परमामृत महाविद्येश्वरी श्वेता भेरुण्डा कुलसुन्दरी सुन्दरी त्वरिता भक्ति संयुक्ता भक्तिवश्या सनातनी भक्तानन्दमयी भक्त भाविता भक्तशङ्करी सर्व निलया सर्वसौभाग्यशालिनी सौभाग्यशालिनी भवना सर्वसौख्यानुरूपिणी कुमारी पूजनरता कुमारी व्रतचारिणी कुमारी भक्ति सुखिनी कुमारी रूपधारिणी कुमारी पूजक प्रीता कुमारी प्रीतिदप्रिया कुमारी सेवका संगा कुमारी सेवकालया आनन्द भैरवी बाल भैरवि भैरवी। श्मशान भैरवी कालभैरवि पुर भैरवी, महा भैरव पत्नी च परमानन्द भैरवी सुरानन्द भैरवी च उन्मादानन्द भैरवी यज्ञानन्द भैरवी च तथा तरुणभैरवी ज्ञानानन्द भैरवी च अमृतानन्द भैरवी महाभयङ्करीतिव्रातिव्रवेकातरस्विनी त्रिपुरा परमेशानि सुन्दरी पुरसुन्दरी त्रिपुरेशी पञ्चदशी पञ्चमी पुरवासिनी महासप्तदशी चैव षोडशी त्रिपुरेश्वरी महाङ्कुशस्वरूपा च महाचक्रेश्वरी तथा नवचक्रेश्वरी चक्रेश्वरी त्रिपुरमालिनी राजचक्रेश्वरी राज्ञी महात्रिपुरसुन्दरि सिन्दूरपुररुचिरा श्रीमत् त्रिपुरसुन्दरी सर्वाङ्गसुन्दरी रक्ता रक्तवस्त्रोत्तरीयका यवा यावक सिन्दूर रक्तचन्दन धारिणी यवा यावक सिन्दूर रक्तचन्दनरूपदृक् चमरी बालकुटिला निर्मला श्यामकेशिनी वज्र मौक्तिक रत्नाढ्या किरीटकुण्डलोज्ज्वला रत्नकुण्डल संयुक्ता स्फुरद् गण्ड मनोरमा कुञ्जरेश्वर कुम्भोत्थ मुक्ता रञ्जित नासिका मुक्ता विद्रुम माणिक्यहाराद्यस्तन मण्डला सूर्यकान्तेन्दु कान्ताढ्या स्पर्शा भूषणा बीजपूरस्फुरद् बीज, बीज दन्तपङ्क्तिरनुत्तमा कामकोदण्डका भुग्न भ्रूकटाक्ष प्रवर्षिणि मातङ्गकुम्भवक्षो हंसी गति विडम्बिनी कर्पूरागरु कस्तूरि कुङ्कुमद्रवलेपिता विचित्र रत्न पृथिवी कल्पशाखितलस्थिता रत्नदीपस्फुरद्रत्न सिंहासननिवासिनी निवासिनी भेद परमानन्दरूपिणी सहस्रदल पद्मान्ता चन्द्रमण्डलवर्तिनि ब्रह्मरूपा शिव क्रोढा नाना सुखविलासिनी हर सेविता शिवा शैवा च रुद्राणि तथैव शिवनादिनी महादेव प्रिया देवी तथैवानङ्गमेखला योगिनी चैव तथोपयोगिनी मता माहेश्वरी वैष्णवी च भ्रामरी शिवरूपिणी अलम्बुसा भोगवती क्रोधरूपा सुमेखला गान्धारी हस्तिजिह्वा च इडा चैव शुभङ्करी पिङ्गला दक्षसूत्री च सुषुम्ना चैव गान्धिनी भगात्मिका भगाधारा भगेशी भगरूपिणी लिङ्गाख्या चैव कामेशी त्रिपुरा भैरवी तथा लिङ्ग गीतिस् सुगीतिश्च लिङ्गस्थालिङ्गरूपदृक् लिङ्गमाला लिङ्ग भवा लिङ्गा लिङ्गा च पावकी भगवती कौशिकी च रूपा प्रियं वदा गृध्ररूपी शिवारूपा चक्रेशी चक्ररूपदृक् आत्मयोनिर्ब्रह्मयोनिर्जगद्योनिरयोनिजा भगरूपा भगस्थात्री भगिनी भगमालिनी भगात्मिका भगाधारूपिणि भगशालिनी लिङ्गाभिधायिनी लिङ्ग प्रिया लिङ्ग निवासिनी लिङ्गस्थालिङ्गिनी लिङ्गरूपिणि लिङ्ग सुन्दरि महासुखा लिङ्गनाम सदानन्दा भगनाम नाम भग नाम सदानन्दा लिङ्गनाम सदा रतिः लिङ्गमालकराभूषा भगमाला विभूषणा भगलिङ्गामृतवृता भगलिङ्गामृतात्मिका भगलिङ्गार्चन प्रीता भगलिङ्गस्वरूपिणी भगलिङ्गस्वरूपा च भगलिङ्ग सुखावः भूकुसुमप्रीता स्वयम् भू स्वयम्भूकुसुमप्राणा स्वयम्भूकुसुमुत्थिता स्वयम्भूकुसुमस्नाता स्वयम्भूपुष्पतर्पिता स्वयम्भूपुष्पघटिता स्वयम् भूपुष्पधारिणी स्वयम्भूपुष्पतिलका स्वयम् भूपुष्पचर्चिता स्वयम् भूपुष्पनिरता स्वयम् भूकुसुमाग्रहा स्वयम् भूपुष्पयज्ञेशा स्वयम्भूकुसुमालिका स्वयम् भूपुष्प निचिता स्वयम् भूकुसुमार्जिता स्वयम् भू कुसुमादानलालसोन्मत्तमानसा स्वयम् भू कुसुमानन्द लहरी स्निग्ध देहिनी स्वयम् भूकुसुमा भूपुष्पवासिनी स्वयम्भू कुसुमा स्निग्धा स्वयम् भूकुसुमात्मिका स्वयं भूपुष्पकरिणी स्वयं भूपुष्पमालिका स्वयं भूकुसुमन्यासा स्वयं भूकुसुमप्रभा स्वयं भू कुसुमज्ञाना स्वयं भूपुष्प भोगिणि स्वयम्भू कुसुमोल्लासा स्वयं भूपुष्पवर्षिणि स्वयं भू कुसुमानन्दा स्वयम्भूपुष्प पुष्पिणि स्वयम्भू स्वयं भूपुष्परूपिणि स्वयं भू स्वयं भूपुष्पसुन्दरी स्वयम्भू कुसुमाराधा स्वयम्भू कुसुमोद्भवा स्वयम्भू कुसुमा व्यग्रा स्वयम्भूपुष्पपूर्णिता स्वयम् पूजकप्राज्ञा स्वयम्भूहोत्र मातृका स्वयम् भूदात्र रक्षित्री स्वयम् भूभक्त भाविका स्वयम्भू कुसुमप्रीता स्वयं भुवन्दकाधारा स्वयम्भूनिन्दकान्तका स्वयम् भूप्रद सर्वस्व स्वयं भूप्रद पुत्रिणि स्वयं भूप्रद सस्मेरा स्वयम्भूतशरीरिणि सर्वलोकोद्भव प्रीता सर्वकालोद्भवात्मिका सर्वकालोद्भवोद्भावा सर्वकालोद्भवोद्भवा कुन्द पुष्प समा कुन्द पुष्प समारतिः कुन्द गोलोद्भव प्रीता कुन्द गोलोद्भवात्मिका स्वयं पूर्वा शिवा शक्ता पाविनी लोक पाविनी कीर्तिर्यशस्विनी मेधाभिमेधा सुर सुन्दरी अश्विनी कृत्तिका पुष्या तेजस्वी चन्द्रमण्डला सूक्ष्मा सूक्ष्म प्रदा सूक्ष्मा सूक्ष्म भय विनाशिनी वरदा भयदा चैव मुक्तिबन्ध विनाशिनी कामुकी कामदा क्षान्ता कामाख्याकुल सुन्दरी सुखदा दुःखदा मोक्षा मोक्षदार्थ प्रकाशिनि दुष्टा दुष्टमती चैव सर्वकार्यविनाशिनि शुक्रधारा शुक्ररूपा शुक्रसिन्धुनिवासिनी शुक्रालया शुक्रभोगा शुक्रपूजा सदारतिः शुक्रपूज्या शुक्र सन्तुष्टा शुक्रवत्सला शुक्रमूर्तिः शुक्रदेहा शुक्रपूजकपुत्रिणी शुक्रस्था शुक्रिणी शुक्रसंस्पृहा शुक्र शुक्रस्नाता शुक्रकरी शुक्रसेव्याति शुक्र महाशुक्रा शुक्रभवा शुक्र शुक्र महा शुक्रा शुक्र शुक्र शुक्राभिधेया शुक्रार्हा शुक्रवन्दकवन्दिता शुक्रानन्दकरी वन्दिता शुक्रा शुक्रोत्साहा सदा शुक्रपूर्णा शुक्रमनोरमा शुक्रपूजक सर्वस्था शुक्रनिन्दक शुक्रात्मिका शुक्र शुक्राकर्षणकारिणी रक्ताशया रक्तभोगा रक्तपूजा सदा रतिः रक्तपूज्या रक्त रक्तस्था रक्तवत्सला रक्तपूर्णा रक्तदेहा रक्तपूजक रक्ताख्या रक्तिनी रक्तसंस्पृहा रक्तसुन्दरी रक्ताभिदेहा रक्तार्हा रक्तवन्दक वन्दिता महारक्ता रक्तभवा रक्तवृष्टिविधायिनी रक्तस्नाता रक्तप्रीता रक्तसेव्यातिरक्तिनी रक्तानन्दकरी रक्त सदानन्द रक्ता रक्ता रक्तपूर्णा रक्तसेव्यक्षिणी रमा रक्तसेवक सर्वस्व रक्तनिन्दकनाशिनी रक्तात्मिका रक्तरूपा रक्ताकर्षणकारिणी रक्तोत्साहा रक्तव्यग्रा रक्तपानपरायणा शोणितानन्द कल्लोलस्निग्धरूपिणी कल्लोल साधकान्तर्गता देवी पार्वती पापनाशिनी साधूनां हृदि संस्थात्री साधकानन्दकारिणी साधकानां च जननी साधक प्रियकारिणी सम्पत्ति सुखदायिनी साधका साधक प्राणा साधका सक्त मानसा साधकोत्तम सर्वस्व साधका भक्त साधकानन्द सन्तोषा साधकारि विनाशिनि आत्मविद्या ब्रह्म विद्या त्रिकूटस्था पञ्चकूटा सर्वकूटशरीरिणी सर्ववर्णमयी वर्ण इति श्रीकालिका नाम्नाम् सहस्रम् शिव इति श्रीकालिसहस्रनाम सम्पूर्णम्